सर्वं श्री गुरुदेव पादारविंदार्पणमस्तु. परात्मिके नमः. Three powerful Devi Upasana mantras. Do it with reverence, faith and love. They can do miracles. Paratmike Namaha. The three powerful Devi Upasana mantras. Mitraya Namaha. Welcome to Energy Circle's VSP 1080 channel. Thank you for the amazing response. Please do not forget to pass it on and subscribe. Thank you very much. Aditya Sakshi, Sampurna Raksha. Om Kram Krim Krum Kraim Kraum Krah काली दक्षिण काली भगसर्पि कृष्ण रूपी परात्मिकायै नमः. ओम क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिण काली भगसर्पि कृष्ण रूपी परात्मिकायै नमः. ओम क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिण काली भगसर्पि कृष्ण रूपी परात्मिकायै नमः. ओम क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिण काली भगसर्पि कृष्ण रूपी परात्मिकायै नमः. ओम क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिण काली भगसर्पि कृष्ण रूपी परात्मिकायै नमः. ओम क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिण काली भगसर्पि कृष्ण रूपी परात्मिकायै नमः. ओम क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिण काली भगसर्पि कृष्ण रूपी परात्मिकायै नमः. ओम क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिण काली भगसर्पि कृष्ण रूपी परात्मिकायै नमः. ओम क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिण काली भगसर्पि कृष्ण रूपी परात्मिकायै नमः. ओम क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिण काली भगसर्पि कृष्ण रूपी परात्मिकायै नमः. ओम क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिण काली भगसर्पि कृष्ण रूपी परात्मिकायै नमः. ओम क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिण काली भगसर्पि कृष्ण रूपी परात्मिकायै नमः. ओम क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिण काली भगसर्पि कृष्ण रूपी परात्मिकायै नमः. ओम क्रां क्रीं क्रूं क्रैं क्रौं क्रः
काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः।
ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः।
ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः।
ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः।
ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः।
ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ क्रां क्रीं क्रूं क्रैं क्रौं क्रः काली दक्षिणकाली भगसर्पिः कृष्णरूपी परात्मिकायै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं
संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी
गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी
गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं सङ्कर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं सङ्कर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं सङ्कर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं सङ्कर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं सङ्कर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं सङ्कर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं सङ्कर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं सङ्कर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं सङ्कर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं सङ्कर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं सङ्कर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं सङ्कर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं सङ्कर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं सङ्कर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं सङ्कर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं सङ्कर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं सङ्कर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं सङ्कर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं सङ्कर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं सङ्कर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं सङ्कर्षणमयी परमेष्ठी
गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी
गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ श्रीं ह्रीं क्लीं संकर्षणमयी परमेष्ठी गुरुरूपिणी पद्माञ्जल्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे
ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं
श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः।
ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे
ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं
श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः।
ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः। ॐ ह्रीं क्लीं श्यामां ब्रह्मरन्ध्रे ज्ञानवैराग्यसिद्धिं वरवरद मातङ्गिन्यै नमः।